सिन्दूरारुणविग्रहां त्रिनयना माणिक्यमौलीस्फुरत् तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहा पाणिभ्यामलिपूर्णरत्नचशङ्करक्तोत्पलं बिभ्रति सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिका। आं श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चितग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहु समन्विता रागस्वरूपपाषाढ्या क्रोधाकारा कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमद्यद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नाग सौगन्धीकल।